पाशांकुश बाणचाप अनिमादिभिरावृता मयूखैरहमित्येव विभावये भवानी। ओम ऋषिरुवाच चंडे च निहते दैत्ये मुंडे च विनिपातिते बहुलेषु च सैन्येषु क्षयतेष्व सुरेश्वरः तदकोपपराधीन चेता शुंभ प्रतापवान् उद्योगं सर्व सैन्यानां दैत्यानामादिदेशः अद्य सर्व बलैर्दैत्या षडशीतिरुदायुधा कम्बूनां चतुरशीतिर्निर्यान्तु स्वबलैर्वृता कोटिवीर्याणि पञ्चाशदसुराणां कुलानि वै शतं कुलानि धौम्राणां निर्गच्छन्तु ममाग्नया कालकादौ हृदा मौर्या कालकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आग्नया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः निर्जगाम महासैन्य सहस्रैर्बहुभिर्वृतः आयान्तं चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् ज्यास्वनैः पूरयामास धरणी गगनान्तरम् ततः सिंहो महानादमतीव कृतवान् नृपा घण्टास्वनेन तन्नादमम्बिका चोपबृंहयत धनुर्जा सिंहघण्टानां नादा पूरितदिङ्मुखा निनादैर्भीषणैः काली जिज्ञे विस्तारितानना तन्निनादमुपश्रुत्य दैत्यसैन्यैः चतुर्दिशम् देवी सिंहस्तथा काली सरोषैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सुरद्विषाम् भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुह विष्णूनां तथेन्द्रस्य च शक्तयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकाययुः यस्य देवस्य यद्रूपं यथा भूषणवाहनम् तद्वदेव हि तच्छक्तिरसुरान्योद्धुमाययौ हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणी साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धुमभ्याययौ दैत्या लम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्गषड्गहस्ताभ्युपाययौ यज्ञवाराहमतुलं रूपय्या बिभ्रतो हरेः शक्तिसाप्याययौ तत्र वाराही बिभ्रती तनु नृसिंहस्य बिभ्रती सदृशं वपुः प्राप्ता तत्र सटाक्षेपक्षिप्तनक्षत्रसंहती वज्रहस्ता तथैवैन्द्री गजराजोपरिस्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा ततः परिवृतस्ताभिरीशा नो देवशक्तिभिः हन्यन्तामसुरा शीघ्रं मम प्रीत्याह चण्डिकाम् ततो देवी शरीरात् विनिष्क्रान्तातिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा चाह धूम्रजटिलमीषा नम पराजिता दूतत्वं गच्छ भगवन् पार्श्वं शुम्भनिशुम्भयोः ब्रूहि शुम्भन्निशुम्भं च दानवावति गर्वितौ ये चान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तु हविर्भुजः यूयं प्रयात पातालं यदि जीवितुमिच्छता बलाबले पादत चेद् भवन्तो युद्धकाङ्क्षिणः तदा गच्छत द्रुप्यन्तु मच्छिवाप्लिषिते नवः यतो नियुक्तो दौत्येन तया देव्या शिवस्वयम्
शिवदूतीति लोकेऽस्मिन् ततः साख्यातिमागता तेऽपि श्रुत्वा वचो देव्या शर्वाख्यातम् महासुराः अमर्षा पूरिता जग्मर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशत्रुष्टिवृष्टिभिः ववर्ष रुद्धतामर्षास्ताम् देवीमवरारयः सा च तान् प्रहितान् बाणान् स्थूलशक्तिमरश्वधान् चिच्छेदलीलयाध्मात धनुर्मुक्तैर्महेशुभिः तस्याग्रतस्तथा काली शूलपातविदारितान् खड्वाङ्गपोतितांश्चारीम् कुर्वती व्यचरत्तदा कमण्डलुजलाक्षेप हत वीर्यान् हतौजसः ब्रह्माणि चाकरोच्छत्रो येन येन स्म धावति माहेश्वरी त्रिशूलेन तथा चक्रेण वैष्णवी दैत्यान्यघान कौमारी तथा शक्त्यातिकोपना ऐन्द्रीकुलिशपादेन शतशो दैत्यदानवाः पेतुर्विदारिता पृथ्वा मृदिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्ता दंष्ट्वाग्रक्षत वक्षसः वाराहमूर्त्या न्यपतश्चक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ती महासुरान् नारसिंही च चाराजौ नादा पूर्णदिगम्बर चण्डाट्टहासैरसुरा शिवदूत्यभिदूषिताः पेतु पृथिव्यान् पतितांस्तांश्च खादाथ सा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषर्देवारि सैनिकाः पलायन परान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धुमभ्याययौ क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमौ पतत्यस्य शरीरतः समुत्पतति मेदिन्यान् तत्प्रमाणस्तदासुरः युयुधे स गदा पाणिरिन्द्रशक्त्या महासुरः ततश्चैन्द्री स्ववज्रेण रक्तबीजमताडयत् कुलिशेनाह तस्याशु बहु शुश्राव शोणितम् समुत्तस्थुस्ततो योधास्तद्रूपास्तत्पराक्रमाः यावन्तम् पतितास्तस्य शरीराद्रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः ते चापि युधस्तत्र पुरुषा रक्तसम्भवा समम् मातृभिरत्युग्रशस्त्रपातातिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यया बवाह रक्तम् पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनम् चक्रेणाभिजगानः गदया ताडयामास ऐन्द्री तमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तम् तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तथासिना माहेश्वरी त्रिशूलेन रक्तबीजम् महासुरम् स चापि गदया दैत्यः सर्वा एवाहनत् पृथक् मातृकोपसमाविष्टो रक्तबीजो महासुरः तस्याः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौ हस्तेना सञ्छतशोऽसुराः तैश्चासुरा सृप्सम्भूतैरसुरैः सकलम् जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चन्द्रिका प्राह सत्वरा उवाच कालीम् चामुण्डे विस्तीर्णम् वदनम् कुरु मत्स्यस्त्रपातसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वम् वक्त्रेणानेन वेगिना भक्षयन्ति चररणे तदुत्पन्नान् महासुरान् एवमेष क्षयम् दैत्यः क्षीणरक्तो गमिष्यति भक्ष्यमानास्त्वया चोग्रा न चोत्पत्स्यन्ति चापरे इत्युक्त्वा ताम् ततो देवी शूलेनाभिजगानतम् मुखेन काली जगृहे रक्तबीजस्य शोणितम्
ततो सावाजघानाथ गदया तत्र चण्डिकाम् न चास्य वेदनाम् चक्रे गदा पातोऽर्पिकामपि तस्याः तस्य देहात् बहु सुस्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गता येऽस्य रक्तपादान्महासुराः तां शकादाथ चामुण्डा पपौ तस्य च शोणितम् देवी शूलेन वज्रेण बाणैरसिभिर्षिभिः जगान रक्तबीजन्तम् चामुण्डा पीतशोणितम् सपपातमही पृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमतुलमवा पुस्त्रिदशा नृपा तेषाम् मातृगणो जातो ननर्ता शृङ्मदोद्धतः ॐ इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्ये रक्तबीजवधो नाम